ये भूता विवसंस्थिताः ये भूता विघ्नकर्तारस्ते गच्छत्वाग्नया हरिः आसनमन्त्रस्य पृथिव्याः मेरपुष्टर्षिः सुतरञ्चन्दः श्रीकौर्मो देवता आसने विनियोगः पृथ्वीत्वया धृता लोका देवी त्वं विष्णुना धृता पञ्चदारे मां देवी पवित्रं कुरु चासनम् अशेषजगदाधारमणन्तं कौर्मरोपिणम् आसनस्य वसत्यर्थम् आत्मानं तं भजे हरिम् अम्मनन्तासनाय नमः यं योगासनाय नमः विं विमलासनाय नमः रं कूर्मासनाय नमः। हस्तो प्रक्षाल्य ओम केशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा ओम गोविंदाय नमः। हस्तो प्रक्षाल्य ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः गोविंदाय नमः। हस्तो प्रक्षाल्य ओम केशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा ओम गोविंदाय नमः। प्रणवस्य वरब्रह्म ऋषिः दैवे गायत्री छन्दः परमात्मा देवता प्राणायामे विनियोगः। संवत्सराणां मध्ये श्रीमतो क्रोधिनाम संवत्सरे उत्तरायणे वसन्त ऋतौ चैत्रमासे शुक्लपक्षे सप्तम्यां तिथौ वासरः इन्दुवासरयुक्तायां पुनर्वसु नक्षत्रयुक्तायां शुभनक्षत्र शुभयोग शुभकर्ण एवं गणविशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य श्रियपतेः पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य अखिलहेय प्रत्येककल्याणगुणाकरस्य अवाप्त समस्तकामस्य निखिलजगदोद्भवसिद्धि संहारकारणस्य श्रीभूसमेत श्री श्रीनिवासस्वामिनः परिपूर्ण अनुष्ठितकटाक्षपथेन श्रीमान् श्रीमतः गोत्रोद्भवस्य कन्येन्द्रगोत्रोद्भवस्य गोपालनामधेयस्य तत्पत्नीः पद्मजानाम्याः सोमकं राजानं वरुणमग्निमन्दारभामहे आदित्यान् विष्णुगं सूर्यं ब्रह्माणं च बृहस्पतिम् इन्द्रावरुणासो मनसमदृप्तं रायस्पोषमयजमाने सुदत्तं प्रजां पुष्ट्यं भोगोतिमस्मासु दत्तं दीर्घायत्वाय प्रतिरदन्न आयुः श्रिये जातश्रिय आनिर्याय श्रियं वयोतिर्गृभ्यो दधाति श्रियं वसानाम दत्तमायन् भवन्ति सख्यस्सविता यजमानस्य पूर्वोक्त संकल्पिता पुण्याहं भवन्तो अब्रवन्तो पुण्याहं कर्मणोऽस्तु स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्ठनेमि स्वस्ति न बृहस्पतिर्ददातु पूर्वोक्त संकल्पित यजमानानां पूर्वोक्त संकल्पिते वचनकर्मणि पुण्याहं स्वस्तिर्भवन्तो अब्रवन्तो कर्मणि स्वस्ति हृद्यास्महव्यै नमसोमसद्ध्या मित्रं देवं मित्रधेयन्नो अस्तु अनुराधान् हविषा वर्धयन्तः शतं जीवेमदरथस्तु वीराः त्रीणि वै देवानां वृद्धानि त्रीणि छन्दागुंसि त्रीणि सवनानि त्रयैमे लोकाः हृद्यामेव तद्वीर्य एषु लोकेषु प्रतितिष्ठति पूर्वोक्त संकल्पित यजमानानां पूर्वोक्त संकल्पित देवयजनकर्मणि पुण्याहं वृद्धिर्भवन्तो अब्रवन्तो कर्मरुच्छतां वृद्धिः समृद्धिः पुण्याहं समृद्धिः आपोहिष्टामयो भवस्तानभूज्य ददातन महेरणा यजक्षसे यो वस्यवतमोरसस्तस्य भाजयते हनः उदतीरव मातरः तस्मा अरण्यमापव यस्य क्षयागिदिन्वद आपो जनयथा जनः हिरण्यवर्णासुचियः पावकार्यासु जातकस्य पोया स्विन्द्रः अग्निं या गर्भं ददिरे विरूपास्तान आपश्च हिरण्यवर्णासुचियः पावकार्यासु जातकस्य पोया स्विन्द्रः अग्निं या गर्भं ददिरे विरूपास्तान आपश्चिद्घुष्यो न भवन्तो या साकुं राजा वरुणो याति मध्ये सत्यान्धते औपश्चञ्जनानां मधुस्सुचयो या पावकास्तान आपश्चिद्घुष्यो न भवन्तो या सा देवादिविकृण्वन्ति भक्षं या अन्तरिक्षे बहुधा भवन्ति या पृथिवी पैसो अन्धन्ति शुक्रास्तान आपश्चिद्घुष्यो न भवन्तो शिवेन मा चक्षुषा पश्यतापस्य मया तनु प्रज्ञापयुक्ताः देवरसा मधुप्रजा मनन्यमहा प्राणेन सह वस्तसागन्न आदित्यस्यामृतवासनां न्यामा तस्मा अरण्यमामो यस्य क्षयाय जन्मथा आपो जनयथा जनः दिविश्रयस्वान्तरिक्षे यतस्वपृथिव्या सम्भव ब्रह्मवर्चसमसि ब्रह्मवर्चसायर्भा येन देवां पवित्रेण आत्मानं पुरते सदा तेन सहस्र
नमस्कारेण पावमान्य पुनन्तमां राजाभक्त्यं पवित्रं जगाध्यापकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्वनीति सह वा पुनातु सोमस्वस्या वरुणस्य वीक्षाः यमो राजा मरुणाभिः पुनात्मा यादवेदामोक्षयस्वामुषाः अक्षयोनां प्रीमहे दातुं नित्याय दातुं यत्नपकये नैरीके स्वस्तिरस्तु नः स्वस्तिर्माक्षेभ्यः शरणाय नमः ఈరోజు మోనికా స్పెషల్ చెప్పండి ఎందుకంటే ఒక प्रातिभागे वर्धनान्य प्रविधेन आसंपर्कयामि मावाहयामि ओम विश्वासतपो भैरकालक्षोरादेन प्रेषिताः ग्रामं सजानयो गच्छन्ति सन्तो वरदाकृतान् कुबेरमावाहयामि ओम ईशान सर्वलोकानां प्रयत्नकः सर्वविद्यानां अद्वितीयो भगवद्गमाय ईशानमावाहयामि आवाहिपति देवता मनसक्का ममाकोतिं वाचः सत्यमसीमहे पशूनां रूपमन्नस्य मयश्रे श्रयतां यशः कर्धमेन प्रजा भूता मयि सम्भव कर्दमां श्रियं वासय मे कुले मातरं बध्नमालिनी आपसृजन्तु स्निग्धानि चिक्लीतवशमे गृहे निज देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनी चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोरकूले त्वत्पादपद्मं महिसन्निधस्त्वां श्रिये जातश्रिय आनिर्याय श्रियं वयोधिऋतृभ्यो ददाति श्रियं वसाना अमृतत्वमायन् भवन्ति सद्यस्समितामि तत्रो महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ओम भानचंद्राय नमः ओम गजाननाय नमः ओम वक्रतुंडाय नमः ओम शूर्पकर्णाय नमः एकसंगप्रणाशिने नमः ओम श्वेतद्वीपवसन्मुक्त पूजितांग्रिगाय नमः ओम शेषपर्वतरूपत्वनप्रकाशनपराय नमः ओम सानुस्थापिततार्क्ष्याय नमः ओम तार्क्ष्याचलनिवासाय नमः ओम मायागूढविमानाय नमः ओम गरुडस्कन्दवासिने नमः ओम अनन्तशिरसे नमः ओम अनन्तचरणाय नमः ओम श्रीशैलनिलयाय नमः ओम दामोदराय नमः ओम नीलमेघनिभाय नमः ओम ब्रह्मादिदेवदुर्दस्य विश्वरूपाय नमः ओम वैकुण्ठागतसद्देव विमानान्तर्गताय नमः ओम अगस्त्याभ्यर्थिताशेषणदृग्गोचराय नमः ओम वासुदेवप्रियाय नमः ओम जनकेष्टप्रदाय नमः ओम मार्कण्डेय महातीर्थजातपुण्यप्रदाय नमः ओम वाक्पते ब्रह्मदात्रे नमः ओम चन्द्रलावण्यदायिने नमः ओम नारायणकेशाय नमः ओम दीपं दर्शयामि सविन्दते विष्णोर्यत्परमं पदं पर्याप्यनन्तरायाय सर्वस्तोमोतिरात्रमुत्तममहर्भवति सर्वस्याप्यै सर्वस्तदित्यै सर्वमेव तेनाप्नोति सर्वं जयति श्रीकान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी सविभ्रमालोकशुभ्रो विभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् हरिः ॐ अग्निमीले पुरोहितं यज्ञस्य देवमृत्विजं होतारं रत्नधातावं हरिः ॐ इषेत्वा भाजवस्तो भाजवस्तदेव वस्तुविता प्रार्पयत् श्रेष्ठतमाय कर्मण आप्यायद्भवत्निय देवभागमोक्षस्वति पट्कोण्डु
वयस्वते प्रजापतिरनवेव अयक्ष्मामावस्तेन ईशतमाकसकं सोऽर्घस्वहेति परिवावृणक्तुद्रुव अस्मिन् गोपतौ स्यात् भक्मेरीजमानस्य पशून्पाहि हरिः ॐ अग्न आयाहि वीतये घृणान हव्यदातये निहोता सत्सि बर्हिषि हरिः ॐ शन्नो देवीरभिष्टय आपो भवन्तु वीतये शम्योरभिस्रवन्तु नः हरिः ॐ ओमित्यग्रे व्याहरेत् नम इति पश्यात् नारायणायेत्युपरिष्टात् ओमित्येकाक्षरं नम इति द्विअक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदं यो ह वै नारायणस्याष्टाक्षरं पदमध्येति अनुपभ्रमः सर्वमायुरेति विन्दते प्राजापत्यं राजस्पोषं गोपत्यं ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुत इति य एवं वेद इत्युपनिषत् राजादिराय धीमहि तन्नो दन्ति प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गि प्रचोदयात् आवाहित सकल देवताभ्यो नमः अनेक दिव्य सुवर्ण मंत्र पुष्पं समर्पयामि यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ते प्रदक्षिणं पदे पदे पापोऽहं पापकर्माहं पापात्मा पापशम्भवः त्राहि मां कृपया देव शरणागतवत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षो जनार्दन आकृष्ण नमस्कारान् समर्पयामि मंत्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्पूजितं मया देव परिपूर्णं ततस्तु मे कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्य सकलं परस्मै नारायणायेति समर्पयामि सर्वं श्री श्रीनिवासार्पणमस्तु। सर्वं श्री श्रीनिवासार्पणमस्तु। प्रसाद स्वामी ధన్యవాదాలు వ్యాపార శుభాకాంక్షలు కొబ్బరికాయ రాండి మళ్ళీ చెప్పలా మూర్తి స్వామి తిరుపతి ఇక్కడ ఇక్కడ ఆసాం అండి రెడ్ కార్డు అయ్యారు ఏబిఎం గారు నాలుగు పిల్లర్లు అయిపోవాలి మాకు ఇవాళ కట్టేవేనా ఇప్పుడు ఇస్తాం మధ్యాహ్నం ఇస్తాను ఈ తయారైపోతే మధ్య రెడీ మేడం మీరు లేడీస్ అందరూ సార్ నీకు టాలెంట్ అయిపోయింది సార్ మేడం మీరు గ్యారంటీ ఈరోజు 50 కొట్టండి మమ్మ రండి సత్యసాగర్ కొంచెం రండి కన్ఫర్మేషన్ అయిపోయింది
మనీ సరే బాగా రావాలని చెప్పి కన్ఫర్మేషన్ మళ్ళీ ఆశీర్వదించండి వాళ్ళిద్దరికి బాలాజీ ఎప్పుడైతే అయిపోవాలి సరే సరే కాదు देवेम शरथः सुवीराः त्रीणि त्रीणि वै देवानां वृद्धानि त्रीणि छन्दागुंसि त्रीणि सवनानि त्रय इमे लोकाः वृद्ध्यामेव तद्वीर्य एषु लोकेषु प्रतितिष्ठति नवो नवो भवति जायमानोऽह्नाङ्केतु रिषसामेत्यग्रे भागं देवेभ्यो विदधात्यायन्प्रचन्द्रमा आस्तिरति दीर्घमायुः विद्युन्नया पतन्ते तविद्योद्धरन्ते मे अभ्याकाम्यानि जनिष्ठो अपोनर्यः सुजात प्रोर्वसी स्थिरतदीर्घमायुः शतञ्जी एव शरथो वर्धमान शतं हेमन्तान् शतमुपसन्तान् शतमिन्द्राग्ने सविता बृहस्पते शतायुषा हविषेमं पुनर्तुः श्रीर्वक्षस्वमायुष्यमारोग्यमावेधा शोभामानं महेयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः शतमानं भवति शतायुः पुरुषस्य तेन्द्रियायुष्येवेन्द्रिये रोचनो रोचमानः शोभनः शोभमानः कल्याणः स्वामी तिरुगुणे చెప్పండి మేడం గారు వెళ్ళండి తీసుకున్నాను వెనక్కి వచ్చేసి తీసుకుంటున్నాను ప్రసాద్ ప్రసాద్ వెనక్కి వచ్చేసి వస్తున్నాను పంతులు గారు వస్తున్నాను అక్కడికే వస్తున్నాను మేడం మనం లేస్తే సరిపోతుంది ध्रुवन्ते राजा वरुणा ध्रुवन्ते वो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम् ఈ అక్షంతలకు పూలు
ఈ అమ్మాయి కూడా ఇవ్వండి. మంచి పోస్టింగ్ కావాలి. పెడుతున్నాను మరి. సుధా సార్ వాళ్ళకి ప్రసాదాలు ఇచ్చింది. అంతా ఎక్కడ హై లెవెల్లో కూర్చుంటే పైన అదిరా అంటే అక్కడ ప్రభులు సార్ అయితే ఇంకా ఎవరైనా చెప్పలేదు చెబితే మీకు చెప్తాం. పెట్టేమని చెప్పారు. హరి హరి ఉష్ణహస్తాభ్యాం ప్రతిగృహ్ణాతు ప్రధ్యాస్మ హవ్యై నమసో మసధ్యా మిత్రం దేవం మిత్రధేయన్నో అస్తు అనోరాధాన్ హవిషా వర్ధయంతః శతం జీవేమ శరథः సువీరాः. అయితే ఒకటేంటంటే 5 లక్షలు మినిమం పాలసీ 5 లక్షల రూపాయలు మినిమం పాలసీ ఫోటో కూడా తీసుకోలేదు మా నేను ఎన్నిసార్లు అన్నాను మీరు ఒక్కసారి రావచ్చు కదా సార్. కలుస్తాను ఓకే సార్ ఓకే సార్ ఓకే సార్ ఓకే ఓకే